महात्म्यवशादुदेति च परा वाक्वाच्यवैचित्र्यसूः तन्मे संविधि सामरस्य मधुना पुष्णातु लोकोत्तरं कलयतु कुशलं नः कोऽपि कारुण्यराशिः। नमोस्तु शब्दविद्याकर्तृकेभ्यो नमो गुरुभ्यः नमो विद्वद्भ्यः। कलिकवलितेऽस्मिन् कालेऽपि प्रत्यहं शास्त्रचर्चा भवतीति नितान्तं समेषां मोदाय एव। मन्येऽहं यदा खलु अयम् आपन्नकालः आरब्धः मासचतुष्टयात् प्राक् ऐदं प्राथम्येन कविकुलगुरुकालिदाससंस्कृतविश्वविद्यालयेनैव अयम् उपक्रमः ऐदं प्राथम्येन आरब्धः, यत् ऑनलाइन माध्यमेन शास्त्रचर्चा भवितुम् अर्हति, गोष्ठी भवितुम् अर्हति, काव्यगोष्ठी भवितुम् अर्हति इति तैरेव प्रतिपादितम्। तद्दृष्ट्वा इदानीं निखिलं संस्कृतजगत् अनेन माध्यमेन अनया पद्धत्या प्रत्यहं शास्त्रचर्चां विधत्ते इति नूनम् एतेषामेव तत्र योगदानं। तदेतत् सर्वस्य कार्यजातस्य ये खलु सूत्रधाराः भवन्ति, दूरदर्शिनः संस्कृतानुप्राणिताः शास्त्रैकनिष्ठाः अस्मद्गुरवः अस्मन्नमस्याः अस्माकं समेषामपि गुरवः कुलगुरवः आचार्याः श्रीनिवासवर्खेडिवर्याः तेषां चरणनलिनयोः प्रणतिततीः विनिवेद्य इतरेभ्यो विद्वन्मचर्चिकाभ्यः प्रणामाञ्जलिं विज्ञापयन् वेदव्याकरणविभागेन अयं कार्यक्रमः आयोज्यते, इयं शास्त्रार्थसभा आयोज्यते इति कृत्वा समेभ्योऽपि अध्यापकेभ्यः अध्यक्षेभ्यश्च नमोवाकं प्रशास्य प्रकृते अपवादपदार्थविमर्शः इत्याख्ये विषये आत्मानं व्यापारयामि, यथा मति यथा शास्त्रं यथा कालञ्च। निखिलमपि पाणिनीयं वाङ्मयम् उत्सर्गापवादविधिनैव उपन्यस्तम् इति तु निर्विवादमेव। यदि अयम् उपायः पाणिनिना न परिकल्पितः स्यात् तर्हि उपचतुस्सहस्रसूत्रैरेव निखिलं वाङ्मयम् अखिलं शब्दप्रपञ्चम् आकलयितुं न शक्तं स्यात्। अतः नितान्तं प्राधान्यं भजते उत्सर्गापवादविधिः। कोऽयं तर्हि उत्सर्गापवादविधिः इति चेत् तत्र सामान्येन किञ्चित् उक्त्वा पुनः विशेषेण किञ्चित् उच्यते, तेन विशेषेण सामान्यस्य बाधः भवति इति स्थितिः। यथा एकस्मिन् लक्ष्ये द्वयोः शास्त्रयोः प्राप्तौ कतरशास्त्रं तत्र प्रवर्तते इति जिज्ञासायां तत्र बहुविधाः उपायाः शास्त्रकृद्भिः परिकल्पिताः। तद् यथा पूर्वपरनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः। पूर्वशास्त्रापेक्षया परशास्त्रस्य बलीयस्त्वं, परशास्त्रापेक्षया नित्यशास्त्रस्य बलीयस्त्वं, नित्यशास्त्रापेक्षया अन्तरङ्गशास्त्रस्य बलीयस्त्वं, सर्वतोपरि अपवादशास्त्रस्य बलीयस्त्वं प्रत्यपीपदन्। अपवादस्य सर्वथा बलीयस्त्वे किं कारणं, किं तत्र बीजं यत् अपवादं सर्वथा बलवत्वं भवति इति जिज्ञासायां तत्र शब्दवारिधिसन्तरणचतुरेण श्रीनागेशभट्टेन येन नाप्राप्तिन्यायः अपवादस्य बलवत्वे बीजम् इति प्रत्यपादि। तदुक्तं तर्हि कोऽयं येन नाप्राप्तिः इति चेत् येन नाप्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इति सम्पूर्णन्यायस्वरूपम्। तत्र येन नाप्राप्ते इत्यत्र यः प्राप्तशब्दः तत्र भावेक्तप्रत्ययः, एवं च प्राप्तशब्दस्य प्राप्तिः इत्यर्थः। तस्य नयसमासे अप्राप्तः इति शब्दः निष्पद्यते। तस्य अप्राप्तशब्दस्य पुनः नकारेण समासे सुप्सुपासमासे नाप्राप्तः इति शब्दः निष्पद्यते। एवञ्च नयद्वयसमावेशेन तत्र प्रकृतेः दृढता सम्पादिता भवति। तस्मात् नाप्राप्तशब्दस्य अवश्यं प्राप्तिः इत्यर्थः। येन इत्यत्र कर्तरि तृतीया, तस्मात् यत्कर्तृक अवश्यप्राप्तौ यो विधिरारभ्यते सः आरभ्यमाणः विधिः
तस्य अवश्यं प्राप्तस्य विधेः बाधको भवति इत्यर्थः आयाति। यथा होढः इति सूत्रेण हकारस्य ढत्वं विधीयते झलि पदान्ते च परे। एवं च हत्वावच्छिन्ने सर्वत्र होढ इति सूत्रेण ढत्वे प्राप्ते दाधिधात्वैव हकारस्य तु घत्वं विधीयते दाधेर्धातोर्घः इति सूत्रेण। एवं च हत्वावच्छिन्ने सर्वत्र ढत्वे सामान्येन प्राप्ते विशेषेण तत्र दाधिधात्वैव हकारस्य घत्वं विधीयते इति कृत्वा विशेषशास्त्रेण सामान्यशास्त्रस्य बाधः भवति। एवं च धुक् धुक् इत्यादीनि रूपाणि सिद्ध्यन्ति इति स्थितिः। इत्थञ्च विशेषशास्त्रेण सामान्यशास्त्रस्य बाधः उक्तः। तदुक्तं नागेशेनापि मूले विशेषशास्त्रोद्देश्यं विशेषधर्मावच्छिन्नवृत्ति यत् सामान्यधर्मावच्छिन्न उद्देश्यताकशास्त्रं तस्य विशेषधर्मावच्छिन्न उद्देश्यताकशास्त्रेण बाधः भवति। अत्र विशेषधर्मः इत्युक्तो व्याप्यधर्मः विवक्षितः। सामान्यधर्मः इत्युक्तो व्यापकः धर्मः विवक्षितः। एवं च व्याप्यधर्मेण व्यापकधर्मस्य बाधः। विशेषशास्त्रोद्देश्यं विशेषधर्मावच्छिन्नं च अत्र दादिधात्ववयवहकारत्वं तत्र च विद्यते सामान्यधर्मोः धात्ववयवहकारत्वम्। एवं च विशेषशास्त्रोद्देश्यं विशेषधर्मावच्छिन्नं च व्यापकतावच्छेदकं भवति इति कृत्वा व्यापकतावच्छिन्न उद्देश्यताकशास्त्रस्य व्याप्यतावच्छिन्न उद्देश्यताकशास्त्रेण बाधः भवति इति स्थितिः। तेन दादेर्धातोर्घः इति सूत्रेण होढ इति सूत्रस्य बाधे कामधुक् इत्यादयः प्रयोगाः सिद्ध्यन्ति। वस्तुतस्तु अस्य अपवादस्य बाधकत्वे किं बीजं किं कारणम् इति चेत् निरवकाशत्वमेव कारणम् इति प्रोक्तम्। अर्थात् उत्सर्गशास्त्रस्य सर्वत्र प्राप्तो अपवादशास्त्रस्य निरवकाशत्वात् अपवादशास्त्रं सामान्यशास्त्रम् उत्सर्गशास्त्रं बाधते। तद् यथा यदि हत्वावच्छिन्ने सर्वत्रापि होढ इति सूत्रेण ढत्वं भवति तदा दादेर्धातोघ इति सूत्रस्य क्वापि प्राप्तिरेव न भवति। एवं च तत् अप्राप्तियोगे अचारितार्थ्यं हि एतस्य बाधकत्वे बीजम् इति उक्तम्। अर्थात् बाध्यशास्त्रस्य अप्राप्तिस्थले बाधकशास्त्रस्य अप्राप्तिरेव बाधकशास्त्रस्य बाधकत्वे बीजं भवति। यदि बाध्यशास्त्रस्य अप्राप्तिस्थले क्वापि बाधकशास्त्रस्य प्राप्तिः न भवति प्रत्युत इत्थं स्थितिः दृश्यते यद् बाध्यशास्त्रं यत्र प्रवर्तते कदाचित् तत्र बाधकशास्त्रस्य प्राप्तिः नास्ति एव। इत्थं च तद् अप्राप्तियोगे अचारितार्थ्यं हि एतस्य बाधकत्वे बीजम् इति उक्तम्। वस्तुतः इदं निरवकाशत्वं चतुर्विधं प्रोक्तं। तदप्राप्तियोगे अचारितार्थ्यम् इति प्रथमं बीजं, तदप्राप्तियोगे अचारितार्थ्ये सति कृते चारितार्थ्यम् इति द्वितीयं बीजं, तदप्राप्तियोगे अचारितार्थ्ये सति कृते अचारितार्थ्यम् इति तृतीयं बीजं, तदप्राप्तियोगे अचारितार्थ्ये सति अपवादशास्त्रप्रवृत्त्युत्तरम् उत्सर्गशास्त्रप्रवृत्तौ अपवादशास्त्रप्रणयन वैयर्थ्यसंभावना इति तुरीयं बीजं प्रोक्तम्। क्रमशः तत् प्रतिपादयितुम् इच्छामि। तदप्राप्तियोगे अचारितार्थ्यम् इति प्रथमं बीजं। तद्यथा हे रमे इति प्रयोगसाधनावसरे रमा सु इत्यवस्थायां हल्ङ्याभ्यदीर्घा सुतिस्य पृक्तं हल् इत्यनेन सुलोपः प्राप्तः। सहैव सम्बुद्धौ च इति सूत्रेण आपः एकारः प्राप्तः। इदानीं हल्ङ्याभ्यदीर्घा सुतिस्य पृक्तं हल् इति सूत्रस्य अप्राप्तिस्थले क्वापि सम्बुद्धौ च इति सूत्रस्य प्राप्तिः न दृश्यते। एवं च तदप्राप्तिस्थले अस्य अप्राप्तेः वशात् सम्बुद्धौ च इति सूत्रेण हल्ङ्याभ्यदीर्घा सुतिस्य पृक्तं हल् इति सूत्रं बाधते। अनेन आकारस्य एकारे कृते रमे सु इति जाते एङ्रस्वा सम्बुद्धे इत्यनेन सुलोपे च हे रमे इति पदं निष्पद्यते। एवं च प्रथमबाधबीजेन यत्र बाधः भवति तत्र अपवादशास्त्रम् उत्सर्गावच्छेदकावच्छिन्ने स्वप्रवृत्तियोग्यतातिरिक्तत्वेन संकोचं करोति। अर्थात् अत्र स्वप्रवृत्तियोग्यसम्बुद्ध्यभवेतपूर्वत्वविशिष्ट आवन्ताङ्गातिरिक्तत्वेन हल्ङ्याभ्य इति शास्त्रीय उद्देश्यतावच्छेदके संकोचं करोति। तेन आवन्ताङ्ग अव्यवहित उत्तरत्व विशिष्ट संबुद्धि सुप्रत्यस्थले हल्ङ्याभ्य इति सूत्रस्य प्रवृत्तिः न जायते,
तेन सम्बुद्धौ च इति सूत्रेण हल्ङ्याम् इति सूत्रस्य बाधः इति प्रथमबाधबीजेन प्रतिपाद्यते। द्वितीयबाधबीजेन तावत् तदप्राप्तियोग्ये अचारितार्थ्ये सति कृते चारितार्थ्यम् इति द्वितीयं बाधबीजं। तद्यथा सर्वेषाम् इति प्रयोगसाधनावसरे सर्व आम् इति अवस्थायां ह्रस्वनद्यापो नुट् इत्यनेन नुट् प्राप्तः, सहैव आमि सर्वनाम्नः सुट् इत्यनेन सुडपि प्राप्तः। नुटः अप्राप्तिस्थले क्वापि सुटः प्रवृत्तिः न दृश्यते। प्रत्युत तादृशानि बहूनि स्थलानि दृश्यन्ते यत्र नुटः प्राप्तिः अस्ति, सुटः प्राप्तिरेव नास्ति। प्रकृते अत्र यदि कथञ्चित् आदौ नुट् क्रियेत तदानीं यदागमपरिभाषया स्थनुट्कस्य आमः आम्त्वेन व्यवहारसत्वात् पुनः सुटः प्रवृत्तिः दृश्यते एव। एवं च तत् अप्राप्तिस्थले अचारितार्थेपि कृते नट् कृते च पुनः सुटः प्राप्तिः अस्ति इति कृत्वा प्राप्तः सुट् नुटं बाधते। इत्थञ्च अस्मिन् बाधबीजे तावत् बाध्यशास्त्रीय उद्देश्यतावच्छेदकावच्छिन्न अपवादशास्त्रीय प्रवृत्ति योग्यतातिरिक्तत्वेन स्वविधेयघटितातिरिक्तत्वेन इति उभयथा संकोचः क्रियते। अर्थात् अपवादशास्त्रीय उद्देश्यतावच्छेदकावच्छिन्न यदि उत्सर्गशास्त्रं पूर्वं प्राप्यते चेदपि न भवति, उस अपवादशास्त्रप्रवृत्त्युत्तरं पुनः उत्सर्गशास्त्रस्य प्राप्तो अपि न भवति इति उभयतः अपि निषेधो भवति। अयमेव निषेधः, अयमेव बाधः तक्रकौण्डिन्यन्यायेन बाधः इत्यपि उच्यते। तद्यथा सर्वेभ्यो ब्राह्मणेभ्यो दधिदीयतां तक्रं कौण्डिन्याय इति उच्यते। इदानीं ब्राह्मणत्वेन कौण्डिन्यगोत्रोत्पन्नस्यापि दधिदानं प्राप्तं चेदपि तक्रं कौण्डिन्याय इति उक्तत्वात् तक्रदानेन दधिदानस्य बाधः। यद्यपि शक्यते च इत्थं कर्तुं यत् तक्रदानात् प्राक् दधिदातुं शक्यते अथवा तक्रदानात् परं वा दधिदातुं शक्येत चेदपि तक्रदानेन अत्र दधिदानस्य बाधः उच्यते। एवं च अस्मिन् बाधे तावत् अपवादस्य प्रवृत्तेः प्राग् यद्यपि उत्सर्गशास्त्रस्य प्रवृत्तिः दृश्यते तदपि बाध्यते। अपवादशास्त्रप्रवृत्त्युत्तरं पुनः यदि उत्सर्गशास्त्रस्य प्रवृत्तिः दृश्यते तदपि बाध्यते इति स्थितिः। तृतीयं बाधबीजं नाम तदप्राप्तियोगे अचारितार्थ्ये सति कृते अचारितार्थ्यम् इति। तद्यथा रमायाम् इति प्रयोगसाधनावसरे रमा ङि इत्यवस्थायां ङेरां नद्यां नीभ्यः इति सूत्रेण ङेः स्थाने आमादेशः प्राप्तः, सहैव याडापः इति सूत्रेण याटपि प्राप्तः। याटः अप्रवृत्तिस्थले क्वापि ङेरां नद्यां नीभ्यः इति सूत्रस्य प्रवृत्तिः न दृश्यते। प्रत्युत यदि अत्र याट् आदौ क्रियेत तदानीम् आवन्ताङ्ग अव्यवहितत्वेन ङेः अभावात् अत्र आमादेशैव न भवति। एवं च तदप्राप्तियोगे अचारितार्थे याडापः इत्यस्य अप्राप्तियोगे अचारितार्थ्येपि तत्कृते याडापः इति कृते अस्य अचारितार्थ्यं ङेरां नद्यां नीभ्यः इत्यस्य अचारितार्थ्यं दृश्यते। तस्मात् ङेरां नद्यां नीभ्यः इति सूत्रेण याडाप इति सूत्रस्य बाधः भवति। बाधे सति आमादेशे आमः पुनः स्थानिवद्भावेन ङित्वबुद्ध्या पुनः याडाप इति सूत्रेण याटीकृते रमायाम् इति पदं निष्पद्यते। अनेन बाधबीजेन तावत् उत्सर्गशास्त्रीय उद्देश्यतावच्छेदकावच्छिन्न स्वीय उद्देश्यतावच्छेदकावच्छिन्नं यत् स्वप्रवृत्तियोग्यस्थलं तत् अतिरिक्तत्वेन संकोचः क्रियते। तस्मात् यदि अपवादशास्त्रप्रवृत्त्युत्तरं पुनः उत्सर्गशास्त्रस्य प्रवृत्तिः अस्ति चेत् तदपि सम्भवति। यथा प्रकृते ङेः आमि कृते आमः स्थानिवद्भावेन पुनः ङित्वबुद्ध्या पुनः याडाप इत्यनेन याट् भवति। एवं च अत्र अपवादशास्त्रस्य स्वप्रवृत्तिरूप एव बाधः, स्वपूर्वप्रवृत्तिरूपः एव बाधः गृह्यते, न तु सर्वथा बाधः। यदि प्राप्यते चेत् तदपि सम्भवति इति उच्यते। चतुर्थं बाधबीजं नाम तदप्राप्तियोगे अचारितार्थ्ये सति अपवादशास्त्रप्रवृत्त्युत्तरम् उत्सर्गशास्त्रप्रवृत्तौ प्रणयनवैर्थ्यसंभावना। तद्यथा कुलम् इति प्रयोगसाधनावसरे
कुलसु इति अवस्थायाम् अतोऽमिति सूत्रेण अमादेशः प्राप्तः, सहैव स्वमोर्नपुंसकादितेन सोर्लुक् अपि प्राप्तः। इदानीं स्वमोर्नपुंसकादिति सूत्रस्य अप्राप्तिस्थले क्वापि अतोमित्यस्य प्रवृत्तिः न दृश्यते। प्रत्युत इति कृत्वा अतोमिति सूत्रेण स्वमोर्नपुंसकादित्यस्य बाधः भवति। बाधे सति पुनः अमादेशे पुनः स्वमोर्नपुंसकादिति सूत्रं यदि प्रवर्तेत तदानीम् अतोमिति सूत्रस्य सूत्रप्रणेन वैयर्थ्यसम्भावना दृश्यते। तस्मात् अपवादप्रवृत्त्युत्तरम् उत्सर्गशास्त्रप्रवृत्तौ अपवादशास्त्रस्य वैयर्थ्यसम्भावना। एवञ्च अस्मिन् बाधबीजे तावत् स्वविहिताश्रयातिरिक्तत्वेन संकोचः क्रियते। तस्मात् अतोऽमिति अमीकृते पुनः स्वमोर्नपुंसकादितेन अम्लुक् न भवति। इत्थं चतुर्विधं बीजं प्रोक्तम् अनवकाशत्वस्य चतुर्विधं बीजं प्रोक्तम्। तत्र द्वितीयबाधबीजेन तावत् यत्र अपवादशास्त्रस्य प्रवृत्तेः प्राक् परञ्च उत्सर्गशास्त्रं न प्रवर्तते, तत्र तृतीयबाधबीजेन तावत् अपवादशास्त्रप्रवृत्त्युत्तरं यदि उत्सर्गशास्त्रस्य प्रवृत्तिः अस्ति चेत् तदपि सम्भवति इति उच्यते। अत्र भाष्यवार्तिकयोः अस्ति कश्चन मतभेदः। वार्तिककृद्भिः तत्र असम्भवे एव बाधकत्वे बीजम् इति उक्तम्। अर्थात् यदि सूत्रं सर्वथा निरवकाशं भवति तदानीमेव बाधते। तद् यथा गङ्गौघ इत्यादिषु प्रयोगेषु यदि आद्गुण इति सूत्रस्य प्रवृत्तिः स्यात् तर्हि वृद्धिरेचि इति सूत्रस्य सर्वथा अनवकाशत्वात् वृद्धिरेचि इति सूत्रम् अनवकाशत्वादेव आद्गुण इति सूत्रं बाधते। तस्मात् सर्वथा असम्भवे एव बाधकत्वे बीजम् इति प्रोक्तं वार्तिककारेण। भाष्यकृता तु सत्यपि सम्भवे बाधनं भवति इति उच्यते। तद्यथा यदि असम्भवेव सर्वथा बाधकत्वे बीजमिति स्यात् तर्हि उरुणुनाव इति प्रयोगसाधनावसरे उरुणयो आच्छादने इत्यत्र एकाचो द्वे प्रथमस्य इत्यनेन प्रथमैकाचः द्वित्वं प्राप्तम्, अजादेर्द्वितीयस्य इत्यनेन द्वितीयैकाचः द्वित्वं प्राप्तं। तर्हि किं स्यात् तत्र चेत् तत्र अजादेर्द्वितीयस्य इत्यनेन द्वितीय एकास्त्वस्य द्वित्वेन प्रथमैकास्त्वस्य द्वित्वस्य बाधः भवति। यदि अत्र असम्भवेव सर्वथा बाधकत्वे बीजम् इति उच्यते तर्हि इदानीम् असम्भवः अत्र नास्ति इति कृत्वा, यतोहि प्रथमैकाच् भिन्नः द्वितीयैकाच्च भिन्नः, एवं च जायतावत् अत्र पृथक् पृथक् भिन्नः द्वित्वम्, अत्र असम्भवः नास्ति इति कृत्वा बाधः न स्यात्, पृथक् पृथक् द्वित्वे च अनिष्टं रूपं स्यात् इति कृत्वा सर्वथा असम्भव एव बाधकत्वस्य बीजम् इति वक्तुं न शक्यते इति भाष्यकृता उच्यते। अनेन प्रकारेण इत्थम् एतत्तु निश्चप्रचं सिद्धं यत् अपवादस्य बाधकत्वं निश्चप्रचमेव। तर्हि तादृशानि बहूनि स्थलानि भवन्ति यत्र अपवादः एकः भवति, बाध्यं तु द्वयं भवति। तर्हि अपवादशास्त्रं किं शास्त्रं बाधेत इति जिज्ञासायां तत्र न्यायद्वयम् उपतिष्ठते। पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति, मध्येपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति। यदि अपवादशास्त्रम् आदौ एव आरब्धं तर्हि तद् अनन्तरस्य विधेः बाधको भवति, न तु ततः उत्तरस्य। तद् यथा एत्येधत्युट्सु इति सूत्रम् एङीपररूपमित्यस्यैव बाधकं भवति, न तु ततः उत्तरस्य ओमाङ्गोश्च इति सूत्रस्य। तेन शिवेहि इत्यत्र वृद्धिः न भवति, अपि तु पररूपमेव भवति। तथैव मध्येपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति उच्यते। यदि अपवादशास्त्रं मध्ये आरब्धं तर्हि पूर्वं विधिं बाधते, न तु उत्तरविधिं। तद् यथा
नासिकादरोष्ठजङ्घादन्तकर्णशृङ्गाच्च इति सूत्रं स्वाङ्गाच्चोपसर्जनात् संयोगपदादिति सूत्रस्यैव बाधकं भवति, न तु उत्तरस्य सहनय विद्यमानपूर्वाच्च इति सूत्रस्य बाधकं न भवति। इत्थञ्च मध्येपवादः पूर्वविधिं बाधते नोत्तरम् इति अनेन न्यायद्वयेन इत्थं बाध्यद्वयस्थले एकस्य बाध्यस्य बाधकं भवति इति आगतम्। कदाचित् यदि अपवादः अन्यत्र चरितार्थश्चेत् अन्तरङ्गशास्त्रेणापि तस्य बाधः भवति। तद् यथा दैत्यारिः इत्यादिषु प्रयोगेषु आद्गुणः इति सूत्रं प्रबाध्य तत्र अगस्सवर्णे दीर्घ इत्यनेन सवर्णे दीर्घे कृते दैत्यारिः इति पदं निष्पद्यते। अयज इ इन्द्रम् इति अवस्थायाम् इदानीम् अन्तरङ्गशास्त्रबलेन गुणः प्राप्तः, अपवादशास्त्रेण तावत् तत्र सवर्णदीर्घः प्राप्तः। इदानीं पूर्वोपस्थितत्वात् अन्तरङ्गशास्त्रेण अपवादशास्त्रं बाध्यते। इत्थञ्च कदाचित् पूर्वं यदि अपवादः चरितार्थश्चेत् अन्तरङ्गशास्त्रेणापि बाध्यते इति स्थितिः। एवं प्रकारेण अपवादपदार्थविषये आपाततः किञ्चित् अत्र निवेदितम्। इतोपि बहवो विषयाः सन्ति। तत्र केवलं परिष्कारचतुष्टयं यत् टीकाकृद्भिः प्रोक्तं तदप्राप्तियोगे अचारितार्थ्यम् इति प्रथमं बाधबीजं, तदप्राप्तियोगे अचारितार्थ्ये सति कृते चारितार्थ्यम् इति द्वितीयं बीजं, तदप्राप्तियोगे अचारितार्थ्ये सति कृते अचारितार्थ्यम् इति तृतीयं बीजं, तदप्राप्तियोगे अचारितार्थ्ये सति अपवादशास्त्रप्रवृत्त्युत्तरम् उत्सर्गशास्त्रप्रवृत्तौ अपवादशास्त्रप्रणयन वैयर्थ्यसंभावना इति चतुर्विधं यत् निरवकाशत्वं प्रतिपादितं तद् इह मया प्रस्तुतम्। अनेन वाचम् उपसंहरामि इति उक्त्वा अत्रैव विरमामि। नमो नमः।